महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचरा महाभूतानि अहङ्कारः बुद्धिः अव्यक्तम् इन्द्रियाणि दश एकं च पञ्च च इन्द्रियगोचराः महाभूतान्यहङ्कारो महा बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारो बुद्धिरव्यक्त इन्द्रियाणि दशैकञ्च चेन्द्रियगोचराः इन्द्रियाणि दशैकञ्च चेन्द्रियगोचराः महाभूताद्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च महा भूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्च